प्रज्ञातस्थितिमधिगते निर्विकल्पे समाधौ शान्तावद्यं स्मितबहुलानन्दसन्दोहमन्तः यत्तद्ब्रह्म स्फुरति यमिनां पूर्णषाड्गुण्यरूपम् सा मे नित्यं हृदि अयमुखी देवता सन्निधत्ताम् श्रीरङ्गनाथशतकोपेतीन्द्रदृष्टं लक्ष्मीसुम्मषड्जिकरुणैकपात्रं श्रीरङ्गवीररघुराक्षतको भरत्यं वेदान्तदेशिकेतीन्द्रमहमुपद्ये पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च पराङ्कुशाद्यवर्याय भूयो भूयो नमो नमः। अत्र समुपस्थितानां सर्वेषां वेदाभिमानिनां वेदाध्येतॄणां सर्वेषाम् अभिनन्दनम् अभिवादनं च कृत्वा ईदृश बहु उपयुक्त आधुनिककाले अपेक्षित कार्यविषये एते महाभागाः वेणुगोपालन् प्राचार्याः ईदृशकार्यक्रमं प्रचालयन्ति। अस्य अग्रे अपि बहुधा विवर्धनम् अस्माभिः इष्यते। यावत् शक्यं तस्मिन् भागं ग्रहीतुमपि अस्माकमपि इच्छा विद्यते। अस्मिन् विषये किञ्चित् वक्तुम् इच्छामि। केवलं यज्ञातं तावदेव न पर्याप्तं। यावत् ज्ञातुं शक्यते तावत् ज्ञाने तावत् तृप्तिः न स्यात्, अलं बुद्धिः न स्यात्। वेदे एव उच्यते, भरद्वाजस्य उपाख्यानं श्रुतिर्वक्ति तिसृभिः पुरुषायुर्भिः तेन यद्यदधीतं तत्सर्वं मुष्टित्रयमितं वेद गिरिमध्ये इति इन्द्रः भरद्वाजं प्रति वक्ति इति तत्र शृणुमः। अनन्ता वै वेदाः आनन्त्यं न केवलं शब्देन अर्थेनापि प्रभावेनापि। वेदार्थस्य प्रभावः लोकं बिभर्ति। धर्मो विश्वस्य जगतः प्रतिष्ठा इति जानीमः। धर्मस्य मूलं वेदो भवति। वेदोऽखिलो धर्ममूलम् इत्यस्ति। अतः वैदिकधर्मेणैव राष्ट्रस्य उत्थानं शक्यते। तत्र अन्यथा विचारस्य अवकाशः एव नास्ति। एतत्तु अधुना नोच्यते, अनादिकालादपि महर्षिभिः एवमेव साक्षात्कृत्य उक्तमस्ति। अतः तस्मिन् वयं सर्वे श्रद्धां कुर्मः। तादृशानां वैदिकानां कृते किञ्चित् उद्बोधनम् आधुनिकदृष्ट्या यदपेक्षितं मया क्रियते। अत्र प्रथमतः श्रुतिरेव वक्ति राष्ट्रं कथं स्यात्। आब्रह्मन् ब्राह्मणो ब्रह्मवत्यसि जायताम् अस्मिन् राष्ट्रे राजन्यैषव्यः शूरो महारथो जायताम् दोग्ध्रीधेनुः कोढा विद्वान् आशुसप्तिः पुरन्धिर्योषाः जिष्णोरथेष्ठाः सभेयो युवाः आस्येजमानस्य वीरो जायताम् निकामे निकामेन पर्जन्यो वर्षतु फलिन्यो नवौषधयः पच्यन्ताम् योगक्षेमो न कल्पताः। अत्र ये ये अंशाः उक्ताः येषां सर्वेषां समावेशेनैव राष्ट्रस्य स्थितिः भवितुमर्हति। अस्मिन् राष्ट्रे इति श्रुतिर्वक्ति। एतत् सर्वं कुत्र स्यात् इत्युक्ते अस्मिन् राष्ट्रे स्यात्। पुण्यभूमौ भारते राष्ट्रे एतद् अपेक्षितम् इति श्रुतिर्वक्ति। सर्वेषां कार्यमस्ति, सर्वप्रकारम् अपेक्षितमस्ति। एतत् साधयितुं न केवलं वेदमन्त्रपाठेन शक्यते, तस्य अर्थज्ञानस्य अपेक्षा अस्ति। प्रायोगिककौशलस्यापि संवर्धनम् अपेक्षितमस्ति। एतदेव महर्षिभिः कृतं। महर्षिभिः न केवलं कण्ठस्थीकृतवन्तः, न केवलं रटनं कृतवन्तः, मन्त्राणाम् अर्थं प्रभावम् अनुभूय उक्तवन्तः। अस्मात् मन्त्रात् एवं साधयितुं शक्यं। बहुषु कार्येषु विनियुज्यते कश्चन मन्त्रः, तस्मात् फलपर्यन्तं वेदानां प्रयोजनमस्ति। तज्ज्ञानं कस्यचित् नास्ति चेत् तेषां निन्दापि कृता विद्यते। वेदेषु यदधीतं विज्ञातं निगदेनैव शब्द्यते अनग्नाविव शुष्कैधः न तज्ज्वलति कर्हिचित्। यैतद्विदुः तैमे समासते इत्यपि श्रुतिर्वक्ति। अतः तद्विषये किञ्चित् इदानीम् अस्माभिः अवधानं देयम् इत्येव मया अत्र प्रस्तोष्यते। प्रारम्भे एतत्तु अद्यत्वे कश्चित् किञ्चित् कार्यं करोति इत्युक्ते
कः BA पठितवान् वा BSc वा BCom वा BE वा आर्किटेक्चर् वा MBBS वा लॉ वा मैनेजमेंट वा इत्यादि बहु जनाः पृच्छन्ति कुत्रापि वेदस्य सम्बन्धः एव न दृश्यते अद्यत्वे यत् पश्यामः अवैलबल वोकेशन इन टुडेस् एजुकेशन टुडेस् इत्युक्ते मेकाले इति कश्चित् आसीत् तेन प्रारब्धम् एतत् सर्वम् एतत् नापेक्षितं चेत् तर्हि अस्माकं वृत्तिपरक अवकाशाः वेदाध्येतॄणां कुत्र अस्ति इति द्रष्टव्यं भवति केवलम् अध्यापनं वा कर्मकाण्डं वा पौरोहित्यं वा एतदुभयमेव अद्यत्वे जनानां मनसि आगच्छति तदतिरिच्यापि यथा श्रुतिर्वक्ति जिष्णुरथेष्ठाः इत्युक्ते तादृश ज्ञानं वेदादेव लभ्यं कथम् इति ज्ञातव्यम् सस्यं सम्यक् यदि अभिवर्धते तदर्थमपि वेदस्य उपयोगः कर्तुं शक्यते फलिन्यो न ओषधयः पच्यन्ताम् इत्यादि वदामः एतत् सर्वं वेदादेव भवति वेदात् सर्वं प्रसिद्ध्यति न केवलं वेदस्य अध्यापनं न केवलं श्रौतस्मार्थकर्मणाम् अनुष्ठानं तदतिरिच्यापि लोकेपि अस्य विनियोगः बहुत्र विद्यते प्राचीनकाले महर्षयः एव सर्वेषां मार्गदर्शिनः आसन् सर्वविद्यानां कृते चतुर्दशविद्याः विद्यास्थानानि इति भवन्ति 64 कलाः इति सन्ति सर्वत्रापि आर्षेयमेव विज्ञानं वेदाधारितमेव सर्वत्र आसीत् अद्यत्वे तत्सर्वं लुप्तप्रायमिव दृश्यते तदस्माभिः पुनरुज्जीवनीयम् वेदे एव इदानीं दृष्टम् आयुषा तेजसा वर्तसा श्रिया यशसा ब्रह्मवर्चसेन अन्नाद्येन तर्पयन्ति अन्नाद्यस्य कृते किं करणीयं वेदात् कथम् एतत् सिद्ध्यति अन्नं तत्र च अन्नपतये अन्नादाय अन्नवते अग्नये अन्नवते अग्नये अन्नादाय अग्नये अन्नपतये तत्र को भेदः अन्नवान् कश्चित् अन्नादः कश्चित् अन्नपतिः कश्चित् को भेदः तेषाम् एतत् सर्वं श्रुतावेव लभ्यते केवलं रटामः घनपर्यन्तं ज्ञायते वर्णक्रमादिकमपि अधीयते किमुच्यते इति न ज्ञायते अब्रकडब्रा इति वदन्ति पाश्चात्याः भवन्तः न किमपि जानन्ति किमुच्यते भवद्भिः इति शब्दः क्रियते शब्दस्तु क्रियते अपि तु शब्दस्य अर्थः न ज्ञायते भवद्भिः वयं वदामः कोऽर्थः इति ते अन्यथा अर्थं वर्णयन्ति तदेव अद्य सर्वत्र प्रसृतं विद्यते तथा न स्यात् यः वेदम् अधीते स एव वेदार्थमपि जानीयात् स एव सम्यक् सर्वान् प्रति बोधयेत् कश्चित् अपार्थं वदति तदपि विरुद्ध्य तस्य समाधानमपि अस्माभिः वक्तव्यं भवति एतस्मिन् विषये वेदाः सन्ति दर्शनानि सन्ति दर्शनशब्दोऽपि वेदादेव आगच्छति कश्चित् साक्षात् करोति न्याय वैशेषिक योग साङ्ख्य मीमांसा वेदान्तादयः आस्तिकदर्शनानि सन्ति नास्तिकेषु दर्शनानि सन्ति अपि तु भारतदेशे सर्वविध ज्ञानस्य उत्थितिः वेदाधारादेव अभवत् तत्र अस्माकम् अभिरुचिः स्यात् तदर्थं काचित् शिक्षणप्रणाली अपेक्षिता तदेव इदानीं NEP इति यदागतमस्ति न्यू एजुकेशन् पालिसि पुरातनस्य न्यू इति नामधेयं सञ्जातं पुरातनं ज्ञानमेतत् अपि तु न्यू एजुकेशन् इत्युच्यते अस्य नाम इदानीं यत् प्रसिद्धम् अस्ति तस्य ओल्ड् एजुकेशन् इति वक्तव्यं भवेत् तत्तु न प्राचीनम् अपि तु वयम् अस्माकं सनातनमेव ज्ञानं न्यू इति वक्तुं तादृशनिर्बन्धे स्मः एतदेव शोचनीयं तस्मात् कथं बहिरागच्छेम इति चिन्तनीयम् अत्र पश्यन्तु केनचित् एकत्र पट्टिका कृता वेदम् अधीत्य शास्त्राणि अधीत्य कश्चित् किं किं कर्तुं शक्नोति अकाडेमिक् केरियर् पात् वृत्तिपरक अवकाशः प्रोफेसर् इत्यादि भवितुमर्हति रिसर्चर् भवितुम् इच्छा स्यात् कस्यचित् अनुसन्धानं संशोधनादिकं कर्तुम् इच्छा स्यात् ट्रान्स्लेशन् कर्तुं बहु अवकाशाः सन्ति वेदार्थं ज्ञात्वा भारतीयभाषासु तेषां वर्णनं कर्तुं शक्यते आर्कैविस्ट् क्यूरेटर् बहु ज्ञानम् इदानीमपि पाण्डुलिपिषु निबद्धमस्ति न बहिरागतमस्ति तादृशानां प्रकाशनं कर्तुं शक्यते आर्कैवल् नाम संरक्षणं प्राचीनस्य बहु
दुर्बलस्य बहुकालं जीर्णवद् इदानीमेव विद्यते बहुकालं न स्थास्यति तेषां संरक्षणं केन कर्तुं शक्यते वैदिकैरेव करणीयं शास्त्रज्ञैरेव करणीयम् एतदेकं भवितुमर्हति एवं अकाडेमिक् अड्मिनिस्ट्रेटर् तत्र प्रबन्धनविषये मैनेज्मेंट विषये अपि शास्त्र आधारितं धर्म आधारितं कञ्चित् वक्तुं वेदज्ञ एव प्रभवति एतत् तैः कर्तुं शक्यते टेक्स्ट् बुक् लिखितुं शक्यते इदानीं यद्यत् पाठ्यते तत्सर्वं व्यर्थम् इति केवलं वचनेन न किमपि भवति मया किञ्चित् नूतनं लिख्यते तन्मास्तु एतद् उपयुज्यताम् इति यदि वयं वक्तुं शक्नुमः तर्हि सामान्यतया जनानां रुचिः भविष्यति इदानीं कश्चित् पृच्छति किं करोमि भोः अन्यत् किमपि मार्गान्तरमेव नास्ति अत एव मया आङ्ग्लं पठ्यते यदि अस्माभिः मार्गान्तरं कल्प्यते तर्हि प्रायः जनाः अत्रापि आगच्छेयुः एकम् आपणमस्ति नगरे तत्रैव सर्वे गच्छन्ति अन्यदपि आपणम् उद्घाट्यतां नाम अत्रापि सम्यक् अस्ति चेत् कश्चित् अत्र आगमिष्यति एवं रूपेण टेक्स्ट् बुक् लेखितुं शक्यते अस्माभिः फेलोशिप् दातुं शक्यते वयं कञ्चित् आहूय पाश्चात्यदेशात् धर्मस्य सम्यक् अध्ययनं कुरु अहं धनं ददामि इति यदि वयं वदामः भवतां तत्र यत् लभ्यते ततोप्यधिकमत्र लभ्यते अपि तु आर्जवेन वस्तुस्थित्या यदि भवता किञ्चित् पठ्यते तर्हि तस्य उत्साहनं क्रियते इति वयं वक्तुं शक्नुमः संस्कृतशिक्षणविषये बहु अस्माभिः कार्यं कर्तुं शक्यम् एवं करियर् पात् मध्ये न्याचुरल् लाङ्ग्वेज् प्रोसेसिङ्ग् इति कम्प्यूटर् सैन्स् मध्ये इदानीं वदन्ति कम्प्यूटर् यन्त्रस्य प्रारम्भकाले आङ्ग्लभाषायाः एव व्यवहारः सञ्जातः आसीत् इति तमिळुभाषया कन्नडभाषया यन्त्रेण अस्माभिः व्यवहारः इष्यते तर्हि तदर्थं किञ्चित् प्रोग्रामिङ्ग् करणीयं भवति तस्य ते न्याचुरल् लाङ्ग्वेज् प्रोसेसिङ्ग् इत्युक्तवन्तः तत्रापि एतत् ज्ञानम् एतत् भाषायाः अनन्तरं तस्य व्याकरणादीनां ज्ञानं कस्यचित् अपेक्षितं कः तत् ज्ञानं दास्यति इदानीं गूगल् वा भवतु ए भवतु चाट् जीपीटी भवतु सर्वत्रापि अन्तः एकं डेटाबेस् अपेक्षितं विभिन्नभाषाणां कृते तद् अस्माभिः कल्पयितुं शक्यते वैदिकभाषा अतिक्लिष्टा अपि भवति सस्वरा भवति तत्र अनेके अंशाः पाश्चात्यैरपि न सम्यक् अवहिताः अस्माभिरेव तत्र मूर्धन्यैः भूत्वा कार्यं कर्तुं शक्यते कम्प्यूटेशनल् लिङ्ग्विस्ट् भवितुमर्हति डेटा अनलिस्ट् भवितुमर्हति अहं कञ्चित् पृष्टवान् कश्चित् सम्यक् वेदमधीत्य कल्वच्चवारम् इति परीक्षा भवति तत्रापि उत्तीर्णः अपि तु अहं पृच्छामि भोः वेदे कुत्रचित् पुरोडाशः कपालः इत्यादि शब्दाः श्रूयन्ते किं भवति तत् कस्य एककपालः कस्य देवतायै द्विकपालः कस्य त्रिकपालः वक्तुं शक्नोति वा एतदपि अपेक्षितं रट्यते मनसि निधीयते अपि तु पञ्चवर्षानन्तरं यदि पृच्छामः प्रायः स्मृतौ न स्यात् अपि तु यदि अर्थः ज्ञातः स्यात् तस्य उपयोगः कृतः स्यात् तर्हि अभिवृद्धिरेव भविष्यति क्लेशो न भविष्यति एवं रूपेण डेटा अनालिसिस् इति मध्ये मम पितृचरणाः अत्यन्तं प्रसिद्धाः आसन् वेदपरीक्षासु तैः एवं पृच्छ्यमानमासीत् कश्चित् क्रमान्तपरीक्षार्थम् आगच्छति चन इति गृहीत्वा च न इति पदद्वयं कुत्र चन इति एकमेव पदं कुत्र एवमेव वदतु एतत् पर्याप्तम् इति ते पृच्छन्तः आसन् कुतः च न भिन्नं भवति कुतः चन एकमेव पदं भवति जानाति वा भवान् इति पृच्छन्तः एवं रूपेण परीक्षा अपेक्षिता न केवलं मेधायाः स्मरणशक्तेः अपि तु अर्थज्ञानस्यापि अपेक्षा अस्ति ईदृशं बहु प्रियमाण मयापि बहुत्र पृष्टमस्ति बहवः विद्वांसः आगच्छन्ति वर्णक्रमः मया पठितः मया बहुत्र पृष्टमस्ति प्रातिहत एवं प्रातिहतरूपस्वरितः विद्यते तैत्तिरीये एवं द्वयोः प्रातिहतः संहितायां पादवृत्तः इति अन्यः प्रकारः विद्यते अनयोः को भेदः इति मया पृष्टम् तत्र कुत्रचित् क्लेशो विद्यते लक्षणेषु प्रातिशाख्यभाष्येषु 7 प्रातिशाख्यभाष्याणि मम सविधे सन्ति तत्सर्वं प्रोग्राम् कृतमस्ति मया एकं प्रोग्राम् लिखितं प्रदर्शयामि प्रोग्राम् वदति भवद्भिः ऐकमत्यं नास्ति एकरूपेण सर्वे न जानन्ति
कुत्रचित् कश्चित् प्रजापतिः इत्यत्र पकारस्य स्वरितः कस्मात् भवति एतत्तु पादवृत्तो वा प्रातिहतो वा एवं लक्षणमस्ति यत्र संहितातः नानापदस्थमुदात्तम् अथ चेत् साम्यतेन स्वर्यते स प्रातिहतः इति प्रातिशाख्ये अस्ति पदविवृत्त्यां पादवृत्तः इत्यस्ति पदे विवृत्तिः पदविवृत्तिः इति कश्चित् वदति पदयोः विवृत्तिः पदविवृत्तिः अन्यः कश्चित् वदति तेन किं भविष्यति सः इधानः इत्यत्र स इधानः इत्यत्र प्रातिहतः इति कश्चित् वक्ति प्रजापतिः इत्यत्र कुतः प्रातिहतो न स्यात् इति अहं पृच्छामि पदयोर्विवृत्तिः इति भवद्भिरुच्यते चेत् नानापदवत् इङ्ग्यम् असङ्ख्याने इति सूत्रं विद्यते इङ्ग्यपदानामपि नानापदत्वम् इष्यते केवलं संख्यायां तत्र द्वित्वं नेष्यते प्रजापतिः इत्यत्रापि प्रजा इति पूर्वपदं तस्य अवग्रहः इति संज्ञा भवति तर्हि प्रजापतिः तत्रापि कुतः प्रातिहतो न स्यात् नो चेत् अनयोर्मध्ये एक एव रक्ष्यताम् एवं यदि कश्चित् पृच्छति एतत् सर्वं मया प्रायः 40 वर्षेभ्यः एतत् अनुसन्धानं मया क्रियते 14 विद्यास्थानेषु तस्मादेतत् सञ्जातं सकलशास्त्रसूत्रकोशः इति मया निर्मितः कम्प्यूटर् यन्त्रे 14 विद्यास्थानानामपि प्रायः 30,000 सूत्राणि एकत्रीकृतानि सर्वशास्त्राणां तेषाम् अध्ययनं कर्तुं शक्यते संशोधनं कर्तुं शक्यते अनुसन्धानं कर्तुं शक्यते तस्य बहु अपेक्षा विद्यते 100,000 विद्वांसः आगच्छन्ति चेदपि कार्यमस्ति अपि तु इदानीं तद्विषये ज्ञानं नास्ति तद्वक्तुमेव एषः अवकाशः मया उपयुज्यते एवं AI एथिक्स् AI रिसर्चर् इत्याद्यपेक्षितं धर्मस्य आधारः नास्ति कुत्रापि धर्माधारेणैव किञ्चित् करणीयं नो चेत् किञ्चित् हीयते इति अस्माभिः प्रदर्शयितुं शक्यं स्यात् पितृचरणाः उक्तवन्तः अस्माभिः यदा यज्ञोपवीतं धार्यते तदर्थं निर्माणक्रमः विद्यते यज्ञोपवीतनिर्माणप्रतिष्ठाक्रमः कश्चिदस्ति तेनैव मार्गेण समन्त्रकेण निर्माणप्रभृति प्रतिष्ठां कृत्वा कश्चित् धरति तस्य शक्तिर्भवति पितृचरणाः एकवारं प्रदर्शितवन्तः कस्यचित् अप्रतिष्ठितस्य यज्ञोपवीतस्य धारणेन जातिज्ञानमेव भवति येन असंस्कृतं यज्ञोपवीतसूत्रं धार्यते सः द्विजा इति उच्यते द्विजत्वं तस्मिन् न भविष्यति तर्हि अनयोर्भेदः कः इति पृष्टे ते एवम् अवदन् एकमेव शब्दम् उभयोरपि उच्यताम् एकस्य शक्तिः अधिका भवति तत्र किञ्चित् एवं द्रष्टुं शक्नुमः वेदे एव किञ्चित् उपाख्यानम् अस्ति प्रायः तत् प्रदर्शयामि पूर्वं बहु तत्र समयस्य अपेक्षा विद्यते तत्र एवं विद्यते अत्र पश्यामः एतत्तु प्रायः तैत्तिरीयशाखिभिः ज्ञातमेव स्यात् नृमेधश्च परुच्छेपश्च ब्रह्मवाद्यमवदयताम् द्वौ ब्रह्मचारिणौ गुरुकुले सहाध्यायिनौ स्तः तेषां कृते आचार्यः वक्ति सामिधेनी नाम शमी नाम्ना वृक्षात् अग्निः यदा मथनेन सञ्जायते स एव शुद्धः अग्निरस्ति तदर्थं तत्समये मन्त्रः कश्चित् वक्तव्यो भवति तस्य सामिधेनी इति नाम सम्यक् इन्धनं कर्तुं ज्वालनं कर्तुं प्रभवति तद्विषये अनयोः तत्र विचारः जातः सः वदति वयं परीक्षां कुर्मः अपि तु आर्द्र इन्धने कुर्मः केवलं मन्त्रेण ज्वाला भवति वा गमेधोऽभ्यवदते स धूमम जनयते परुच्छेपोऽभ्यवदते सोऽग्निमजनयते तर्हि द्विमेधा परुच्छेपं प्रति ऋष इत्यब्रवीत् त्वं ऋषि सञ्जातोऽसि त्वया ज्वाला उत्थापिता मया केवलं धूमेव यत् समावद्विद्व कथा त्वम् अग्निमजीजनः नाहमिति सः वदति सामिधेनीनामेवाहं वर्णं वेदेत्यब्रवीत् अहं मन्त्राणामर्थं प्रभावं सम्यक् जानामि मयाप्यधीतमस्ति उभावपि समावदेव विद्वत् तर्हि तत्र अन्योप्यंशः कश्चिदस्ति श्रद्धाप्यपेक्षिता अस्माकम् अहोबिलमठे 40 पट्टे केचन स्वामिपादाः आसन् येषां लक्ष्मीनरसिंहसाक्षात्कारः आसीत् ते प्रायः
सार्धशतवर्षात् पूर्वम् आसन् अस्मिन् प्रान्ते मधुरै प्रान्ते आसन् तोरिमान् इति स्थाने आसन् क्रमशः घनान्त अध्ययनं कृतवन्तः अपि तु मन्त्रसाक्षात्कारवन्तः आसन् सत्तर्कवाचस्पतयः इति बहुशास्त्रेषु प्रसिद्धः तेषां काले 1891 नवम्बर् 22 इति एकं गेजेट् मध्ये ब्रिटिशर् समये लिखितमस्ति कारीरी इष्टिः तैः अनुष्ठितः वृष्ट्यर्थं बहोः कालात् वृष्टिर्नासीत् अनावृष्ट्या जनाः पीडिताः तैः कारीरी इष्टिः अनुष्ठिता सम्यक् वर्षत् तत्समये तैः लिखितं तत्र एते यदा यज्ञम् अनुष्ठातुं गतवन्तः छत्रं गृहीत्वा गतवन्तः इति तत्र लिखितमस्ति येषां तादृशी श्रद्धा विद्यते पुनरागमनकाले ते एके एव अनार्द्राः आसन् अन्ये सर्वे आर्द्राः आसन् एवं तत्र लिखितमस्ति तदेव भेदाय कल्पते अहमपि जानामि भवानपि जानाति अहमग्निं पश्यामि इदानीमेव मन्त्रोच्चारणकाले एव आगच्छति इति पश्यामि भवान् आगच्छेद्वा न वा इति सन्देग्धि तत्र क्लेशः भवति एवं रूपेण यदि प्रायोगिकरूपेण मन्त्राणाम् अर्थं जानीमः तत्र क्लेशः एव न भविष्यति एवं रूपेण बहुधा तत्र किञ्चित् वदामि अन्यदपि अत्र चिन्तनीयमस्ति एतत् खगोलविषये बहु कार्यं वेदेभ्यः कर्तुं शक्यते वेदाङ्गज्यौतिषं यद्भवति तद्विषये अस्माकं ज्ञानमेव नास्ति ममापि नासीत् एतदेवमस्ति तैत्तिरीय आरण्यके अहं वेदभाष्यं पठितवान् अस्मि वेदाङ्गानि अधीतवान् अस्मि तथापि भूः प्रपद्ये स्वः प्रपद्ये इत्यनुवाके किञ्चित् उक्तं विद्यते तद्विषये कदाचित् केनचित् विज्ञानिना संवादः सञ्जातः बेङ्गळूरुनगरे तत्समये आरण् अय्यङ्गार्याः इति सन्ति इदानीम् 80 वर्षीयाः अपि तु प्राचीनपरम्परायां श्रद्धावन्तः ते अपि संस्कृतम् अधीतवन्तः तेषां पितृचरणाः साहित्यसदनमिति संस्कृतसाहित्यसदनं मैसूरुनगरे ते चालितवन्तः तैः एतद् विमृष्टमस्ति तत्र एवमुच्यते ध्रुवः नाम नक्षत्रविशेषमस्ति ध्रुवस्य विषये एतन् मन्त्रं वक्ति चतुर्जालं ब्रह्मकोशं यं मृत्युर्ना उपशरितं प्रपद्ये देवान् प्रपद्ये देववरं प्रपद्ये तदनन्तरं ब्रह्मणः वर्मणः तत्र कश्यपस्य यस्मै नमः तच्छिरो धर्मः मूर्धानं ब्रह्मोत्तर अहमित्याद्यस्ति एतस्य ज्ञानं कथं भवेत् इति चेत् माम् आहूय टेलिस्कोप् द्वारा प्रदर्शितवन्तः अस्मिन् मन्त्रे एतदेव उच्यते भोः भवन्तः मन्त्रत्वेन चिन्तयन्ति अभयं चतुर्थम् इत्युक्तमस्ति अभयं नाम ध्रुवनक्षत्रम् अभयध्रुव इत्युच्यते 27,000 स्थानात् न प्रच्युतं तस्मात् ध्रुवम् इति नाम तस्य सञ्जातम् एकस्य नक्षत्रस्य 100 संवत्सराणि भवन्ति द्वितीयनक्षत्रपर्यन्तं गन्तुं सामान्यतः नक्षत्रगणेषु वेदेषु कृत्तिका नक्षत्रम् अग्निर्देवता इति प्रारभ्य उच्यते अद्य पञ्चाङ्गेषु अश्विनीतः आरभ्य उच्यते अश्विनीतः रेवतीपर्यन्तं पञ्चाङ्गेषु पश्यामः श्रुतौ तावत् कृत्तिकाः प्रथमं विशाखे उत्तमं तानि देवनक्षत्राणि अनुराधा प्रथमम् अपभरणीरुत्तमं तानि यमनक्षत्राणि इत्युच्यते तर्हि अस्मात् किं ज्ञायते तैत्तिरीये कृत्तिकाः प्रथमम् इत्यस्य कृत्तिका नक्षत्रम् अग्निर्देवता इत्यारभ्य अपभरणी नक्षत्रं यमो देवता इत्युच्यते तस्मात् कालात् इदानीं यदि अश्विनी प्रथमनक्षत्रमस्ति 400 संवत्सराः गताः इत्यर्थः 100 संवत्सरे एकस्य नक्षत्रस्य चलनं भवति एवं 27 नक्षत्राणां कृते 27,100 संवत्सराः अपेक्षिताः तर्हि प्रथमतः भरणीः भवति यदि 700-200 वर्षानन्तरम् इदानीं पुनः 700-200 वर्षाः भवन्ति चेत् तैः प्रदर्श्यते एकं साफ्ट्वेर् विद्यते स्टेल्लेरियम् इति अस्माभिः इदानीं तत्र संस्कृतद्वारा सर्वं योजितं यद्यपि अन्यैः कृतमस्ति इदानीं वयं द्रष्टुं शक्नुमः कृत्तिकाः इति संस्कृते द्रष्टुं शक्नुमः तत्र एवं दृश्यते अस्मिन्नेव अस्ति तत्र अपि तु अत्र द्रष्टुं स्पष्टता नास्ति एतदर्थं साफ्ट्वेर् इदानीं विद्यते तेन किं भविष्यति अत्र पश्यन्तु
धर्मो मूर्धानं ब्रह्मोत्तर अहनुर्यज्ञोधर विष्णुरहृदयगं संवत्सर प्रजनमस्तिनो भूरुपादा वत्रिन्मध्यं मुत्रावरुणावरुपादा वग्निष्पुच्छस्य प्रथमं काण्डन्ततैन्दस्ततः प्रजापतिरभयं चतुर्थं स वा एष दिव्यशाक्वरशिशुमारः तगं मय एवं वेद अपपुनर्मृत्युञ्जयति जयति स्वर्गं लोकं नाध्वनि प्रमीयते नास्तु प्रमीयते नाकुलो प्रमीयते नानपत्यः प्रमीयते इत्यादि बहु विस्तृतम् अस्य विशेषः एवमस्ति स्वाध्यायब्राह्मणस्य समापनमेतत् स्वाध्यायब्राह्मणमेव वेदाध्येतव्यः इति वदति स कारणं वदति तत्र अन्ते कः अस्माभिः आसादनीयः इत्युक्ते अभयं चतुर्थं ब्रह्म एतत् शान्तम् अमृतम् अभयम् एतत् ब्रह्म इति उपनिषदपि वक्ति तादृशब्रह्मणः प्राप्तिः ज्योतिरूपेण द्रष्टुं शक्यम् अस्माभिः एवम् अत्र पश्यन्तु इदानीं परह्यः अहं चेन्नैनगरे आसम् तत्र काचित् अस्माकम् अहोबिलमठे भगवद्गीता विद्वत्सभा सञ्चालिता तत्र परीक्षाधिकारिरूपेण गतवान् तत्समये भगवतः दर्शनकरणे अस्माकम् अहोबिलमठे बहूनां सालग्रामाणां पूजा प्रतिदिनं चलति तद्दिने सः आराधकः इदानीं पूर्वं मद्रपुर्यां विश्वविद्यालये आसन् डाक्टर् पद्मनाभन् महाभागाः आसन् ते स्वीकार्यं भवन्ति ते तद्दिने आराधकाः आसन् ते प्रदर्शितवन्तः ईदृशमेकं सालग्राममस्ति तस्य शिंशुमारचक्रसालग्रामम् इत्युच्यते तत्र नीचैः वयं द्रष्टुं शक्नुमः शिंशुमाररूपमस्ति तत्र रेखारूपेण सालग्रामे विद्यते एतदेव अभयं ब्रह्म इति श्रुतिर्वक्ति भोः एतद्रूपम् अस्माभिः तत्र खगोळे द्रष्टुं शक्यते तत्र एकनिमेषात् न्यूनम् एकं वीडियो विद्यते तस्मिन् एतत् द्रष्टुं शक्यते 14 नक्षत्राणां योजनेन एतद् अभयध्रुवं भवति 14 नामानि दत्तानि अस्मिन् मन्त्रे तदर्थमेव धर्मोत्तराहं प्रारभ्य एवं 14 नक्षत्राणि तेषाम् आकारः शिंशुमार इव भवति तत्तत् द्रष्टुं शक्यते तदस्मिन् सालग्रामे दृश्यते अस्माभिः पूजा क्रियेत मन्त्रः पठ्येत यदि अर्थः न ज्ञायते तर्हि वयमपि अन्धाः इव भवेम यदि अनन्धाः भवितुम् इच्छामः तर्हि अवश्यं वेदानामर्थस्य अनुसन्धानं करणीयं न केवलं पठनेन भवति प्रयोगेन भवति तत्र प्रदर्शनेन शक्यते बहुभिः एवं कृतमस्ति तत्सर्वम् एकत्रीकरणीयम् एतत् सर्वम् आयोज्य मया एकं षण्मासात्मकम् एकं कार्यक्रमं कृतं वेदलक्षणविषये तत्तु सर्वकारेणापि अभ्युपगतम् IKS डिविषन्तः ते अपि बहु तस्य श्लाघनं कृतवन्तः तत्र षण्मासाभ्यन्तरे वेदलक्षणज्ञानं चतुर्णामपि वेदानाम् अनन्तरं एकवर्षे वेदाङ्गानाम् अध्ययनं वर्षद्वये वेदभाष्यस्य अध्ययनं ग्रन्थशः न क्रियते ग्रन्थोक्तस्य अनुसन्धानरूपेण एतत् कार्यते इति अस्माभिः चिन्तितमस्ति मया किञ्चित् अस्माकं ब्रोषर् आनीतमस्ति यदि कस्यचित् रुचिरस्ति तत् द्रष्टुं शक्यते एवं यदि वयं यद्यत् वदामः ज्ञात्वा वदामश्चेत् तस्य प्रयोगं प्रदर्शयितुं शक्नुमश्चेत् न कोऽपि अस्मान् अपवदति तत्र कुत्रापि अवमानना न भवति अवश्यं बहुमानं भविष्यत्येव कश्चित् जानाति इत्युक्ते सर्टिफिकेट् कोऽपि न पृच्छति भवतां सविधे डाक्टरेट् अस्ति वा इति न कोऽपि पृच्छति पाणिनेः कृते डाक्टर् पाणिनि इति न कोऽपि लिखति वेदव्यासस्य डाक्टर् व्यासः इति न कोऽपि लिखति नापेक्षितं तेषां ग्रन्थोपरि परशतं डाक्टरेट्स् भवितुम् अर्हन्ति ज्ञानमेव यत्र कुत्रापि गत्वा बहुमानाय कल्पते उपयोगाय कल्पते तत्तु वेदे निहितं वेदशब्दस्यैव ज्ञानमित्यर्थः तर्हि तद् ज्ञानं यन्निहितमस्ति तद् यदि वयं बहिरानेतुं शक्नुमः तर्हि बहु सौकर्याय भविष्यति एवम् अन्यदपि अस्ति किञ्चिदेवं पश्यामः प्रजापतिर्वरुण अयाश्वमनयते स स्वां देवतामार्चते इति वयं वदामः तत्र किमुच्यते स पर्यदीर्यत इत्युच्यते किम् एतत् पर्यदीर्यत इति स्वां देवतामार्चते इति किमेत् स अनन्तरं वामनं चतुष्कपालम् अपश्यते तन्निरवपते इत्यादि उच्यते किं सञ्जातं को दोषः शब्दात् किं ज्ञायते तत्र विरोध इव भाति प्रजापतिः दानं करोति तस्य क्लेशः आगच्छति किन्तु मन्त्रः वदति यावतो अश्वान् प्रतिगृह्णीयात्
तावतो वारुणान् चतुष्टपालान् निरूपयेत् प्रतिगृहीता प्रायश्चित्तं कुर्यात् इति मन्त्रात् ज्ञायते दाता तत्र क्लेशम् अनुभूय यागं कृतवान् इति उपाख्याने उच्यते तर्हि कथम् अर्थः ज्ञातव्यः प्रतिगृह्णीयात् इत्यस्य प्रतिग्राहयेत् इत्यर्थः दद्यादित्येव अर्थः इति मीमांसायां विव्रियते एतद् अस्माभिः एतदेव साकमेव विव्रियते अतः अध्ययनपरम्परायाम् अर्थेन साकं प्रायोगिककौशलेन साकम् अभिवृद्धिः कार्या भवति एतत् अन्यत् किमपि पश्यामः एतत् मया एवं क्रियते एकैकस्य शास्त्रस्य एकं चार्ट् क्रियते एक चार्ट् रूपेण डेटाबेस् भवति एतत् सर्वं निर्मितमस्ति सकलशास्त्रस्य सूत्रकोशः एवम् अस्ति अलङ्कारशास्त्रस्यापि कृतम् अस्माभिः एवं सर्वेषां शास्त्राणाम् एवं ओवर्व्यू किं भवति अस्मिन् शास्त्रे किमुच्यते प्रमेयं किं कथं विभागः कृतः कथं लक्षणमस्ति कथं परीक्षा क्रियते कथं तस्य विनियोगः भवति इति एकैकस्य कृते तत् 40 वर्षेभ्यः एतत् कृतमस्ति एवम् एकः अंशः गृह्यताम् अग्न्याधानं विहितमस्ति आहिताग्निः भवेत् कश्चित् यागं कर्तुं तत्र विभिन्नप्रकारकसंभाराः उक्ताः मृदः एव 7 प्रकाराः उक्ताः सिकताः ऊषाः आखुकरीशं वल्मीकवपा सूदः वराहविहतं शर्कराः 7 प्रकाराः पार्थिवाः संभाराः पृथिवीविकाराः तेषु को भेदः कुतः ते एव अपेक्षिताः यद्वा वानस्पत्याः भवन्तु वृक्षेभ्यः अपि 7 वानस्पत्याः संभाराः उक्ताः तत्रैव अश्वत्थः उदुम्बरः पर्णः पलाशः शमी विकङ्कतः अशनिहतः वृक्षः पुष्करपर्णम् एवं 7 वानस्पत्यसंभाराः उक्ताः मया 15 दिनेभ्यः पूर्वम् अत्रैव आगत्य विश्ववेदिकसम्मेलनसमये जलविषये मया उक्तं 100 प्रकाराः जलानि सन्ति श्रुतौ उक्ता तद् मया तत्समये तद्विषये अस्माभिः इदानीं किञ्चित् प्रयोगः क्रियते बहवः जनाः मां पृच्छन्ति अहं कूपजलमेव पिबामि नलादित् आगच्छति तद् न पिबामि अपि तु किमर्थमेतत् इति कश्चित् पृच्छति एकवारम् IIT कान्पूर् मध्ये गन्तव्यमासीत् पूर्वं मया पृष्टं कूपव्यवस्था अपेक्षिता एवमेव तत्र स्वयंपाकव्यवस्था अपेक्षिता तत्र काष्ठान्यपेक्षितानि पीतलपात्राणि कांस्यपात्राणि अपेक्षितानि इत्यादि उक्तम् अपि तु महताम् आचार्याणां पितॄणाम् अनुग्रहेण एवं सञ्जातं तत्समये यः प्रधानमन्त्री आसीत् तस्य देशस्य सः एकं पत्रं लिखितवान् सर्व चीफ् सेक्रेटरी कृते एतेषां कृते सर्वं सौकर्यं कल्प्यतां ते किञ्चित् नूतनं कार्यं कृत्वा प्रदर्शयन्ति भवताम् तेन लिखितं he should be well settled PV नरसिंहराव wrote to all the chief secretary well नाम कूपस्य व्यवस्था क्रियता IIT कान्पूर् मध्ये एतत् कृतं तैः सप्ताहं यावत् मया ट्रैनिङ्ग् दत्तम् अनन्तरं तत्र डैरेक्टर् पृष्टवान् भवतां कुतः एषः निर्बन्धः इति तेन पृष्टं तौ तु तद्विषये एकघण्टात्मकम् उपन्यासं करोमि वेदेभ्यः एव वदामि इति मया उक्तम् अपि तु ततः पूर्वम् एकः प्रश्नः मया कृतः ममैव साकं कश्चन जर्मनीतः आगतवान् अस्ति सः अपि प्रशिक्षणं ददाति भवतां कम्प्यूटर् मध्ये सः मिनरल् वाटर् जर्मनीतः आनयति भारते मिनरल् वाटर् अस्ति चेत् सः न पिबति स्वदेशादेव मिनरल् वाटर् आगत्य तदेव आनीय पिबति तस्मै भवद्भिः सर्वव्यवस्था कृता खलु भवतु अहं जर्मनी देशात् न इच्छामि भारते एव कूपजलम् इच्छामि को दोषः इति मया पृष्टः तैः उक्तं सत्यं भोः भवद्भिरुक्तं तत् सत्यम् अस्माभिः बहु व्ययः क्रियते तस्मै भवन्तस्तु जानन्ति तर्हि वदन्तु नाम अनन्तरं तत्समये मया तस्मिन् नियमविषय वेदाध्येतुः नियमविशेषाः उक्ताः सन्ति संवत्सरमेतद्वतञ्चरेत् 2 वा मासौ तत्र उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीत स्वयम् उद्धृत्य परिपूतात् जलात् कार्यं कुर्वीत स्वयम् उद्धर्तव्यम् इत्यस्मात् बोर्वेल् जलमपि मया न पीयते मया नोद्ध्रियते यन्त्रेण उद्ध्रियते अनन्तरं
मया उद्धृतम् अद्य उद्धृत्य श्वः प्रयोक्तुं न शक्यते एकदिनपर्यन्तमेव सूर्यरश्मिभ्यः एव जलस्य शुद्धिरस्ति परिपूतं नाम सूर्यरश्मिना परिपूतम् उद्धृतं च परिपूतं च जलमेव क्रियार्थम् उपयुज्येत व्रतं तपस्वी पुण्यो भवति इति श्रुतिर्वक्ति कश्चिदेवं नियमम् अनुतिष्ठति चेत् तपस्वी पुण्यो भवति इति श्रुतिर्वक्ति एवमेव खलु महान्तः महर्षयः नियमेन तपसा श्रमेण साधितवन्तः अन्वैच्छन् देवाः तपसा श्रमेण इत्यस्ति अतः तादृशश्रमः तपः पुनः यदि नियमः आगच्छति अवश्यं पुनः उच्चितिः भविष्यति राष्ट्रोत्थितिः धर्मेणैव वैदिकधर्मेणैव शक्यते अत्र तु सन्देहो मास्तु अतः एवं बहु वक्तव्यं विद्यते बहु अस्माभिः मुद्रापितं बहु पाठनार्थं सिद्धीकृतमस्ति अपि तु यदि समीचीनाः अधिकारिणः आगच्छन्ति चेत् एतत् ज्ञानं वितीर्य वयमपि तत्र किञ्चित् तृप्तिम् अनुभवामः ऋषीणां कृते ऋणं यदस्ति तदस्माभिः अपाकृतं भवितुमर्हति तत्र त्रयाणां कृते ब्राह्मणः जायमान एव ऋणवान् जायते इत्युक्तमस्ति ब्रह्मचर्येण ऋषिभ्यः यज्ञेन देवेभ्यः प्रजया पितृभ्यः इत्युच्यते अतः आनृण्यार्थम् अस्माकं ऋणस्य अपाकरणार्थं वयं यदि ऋषिऋणरूपेण वेदस्य अर्थसहितं प्रयोगसहितं तस्य ज्ञानं यदा आसादयामः तर्हि लोककल्याणाय अवश्यं भविष्यति राष्ट्रस्य उच्चतीये भविष्यति एवम् उक्त्वा अनन्तरं पुनः किञ्चित् शिक्षाविषये वक्तव्यमस्ति तत्समयेपि किञ्चित् ददामि एतदेव प्रोग्रामिङ्ग् यत् कृतम् अस्माभिः तत्र स्वरितविषये एवं प्रत्येकस्य विषये प्रोग्राम् कृतमस्ति मम सविधे त्रयः तादृशाः छात्राः सन्ति वेदाध्ययनं प्रमाणं कृतवन्तः एम्टेक् कृतवन्तः IIT चेन्नै मध्ये कश्चित् एम्टेक् गोल्ड् मेडलिस्ट् अस्ति IIIT बेङ्गलूरु मध्ये एम्टेक् कश्चित् अस्ति इण्डियन् इन्स्टिट्यूट् आफ् सैन्स् मध्ये एम्टेक् कश्चित् कृतवान् अस्ति त्रयोपि वेदम् अधीतवन्तः त्रयोपि प्रोग्रामिङ्ग् कुर्वन्ति इदानीं मम किमपि अपेक्षितं तर्हि कर्तुम् एवं सव्यसाचिनः अस्माकं लब्धाः सन्ति उभयक्षेत्रेष्वपि निष्णाताः इदानीम् अस्माकं शनैः आगच्छन्ति इदानीम् अन्यौ द्वौ आगतवन्तः अध्ययनमपि कुरुतः प्रोग्रामिङ्ग् अपि कुर्वन्तः एवं क्रमेण अहम् इच्छामि सर्वे वैदिकाः अन्यज्ञाने अवश्यं निष्णाताः भवितुमर्हन्ति यद्वैदिकं तद् लोकेपि भवति यल्लौकिकं वेदे न भवितुमर्हति एतत्तु मीमांसा न्याये उच्यते ये एव वैदिकाः शब्दाः ते तावत् असाधारणाः ये लौकिकाः ते वेदेष्वपि दृश्यन्ते एवं रूपेण अस्माभिः ईदृश उच्चितिः भवतु अहं बहु सन्तुष्टोऽस्मि वेणुगोपालाचार्याणाम् उद्यमेन एकं स्थानं स्यात् अधिकारिणः स्युः तेषां द्वारा एतद् अस्माकं प्रयोगः भवतु नाम शक्यते वा अद्यत्वे कश्चित् तादृशः सम्यक् निष्णातः वेदेषु श्रद्धावान् अपि स्यात् कार्ये कुशलोऽपि स्यात् तर्हि क्रियावानेष ब्रह्मविदां वरिष्ठः इति श्रुतिर्वक्ति यदि क्रियावन्तः भवेम तर्हि अवश्यं सर्वेषां क्षेमाय कल्पते एतदुक्त्वा अद्य विरमामि पुनः किञ्चित् शिक्षाविषये वक्तव्यमस्ति एवमेव अवधाय किञ्चित् तस्मात् लाभः अस्ति चेत् अवश्यम् अनुभवन्तु धन्यवादाः।